श्रीगणेशाय नमः। श्रीमत्शंकराचार्यकृतं गणेशपञ्चरत्नम् मुदाकरातमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासलोकरञ्जकम् अनायकैकनायकं विनाशितेभ्यदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं नमामि तं विनायकम् न ते तरातिभीकरं नवोतितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदोद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्य दत्तकुञ्जरं तरेदरोदरं वरं वरेव वक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरं नमस्करोमि भास्वरम् अत्किञ्चिनार्थमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशवेशनं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजहमचिन्तरूपहन्तिहीनमन्त्रणाय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्यहं प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् आरोग्यतामदोषतां सुसाहितीं सुपुत्रितां समाहुतायुरष्टभूतिमभ्युपैति सोऽचिरात्। श्रीमत्शंकराचार्यकृतं गणेशपञ्चरत्नं सम्पूर्ण।